प्रिय भक्तों, जहां शनि देव का स्मरण किया जाता है वहां उनकी कृपा से भक्तों के जीवन की सभी समस्याएं समाप्त हो जाती हैं। शनि देव जो कर्मों का न्याय करते हैं, अपनी दयालु दृष्टि से जीवन के कष्टों का निवारण करते हैं। इसीलिए उन्हें दंडनायक और कर्म फलदाता कहा जाता है। सूर्यपुत्र न्यायकारी शनि देव महाराज सभी कष्टों को हरने वाले आज उनके इस चमत्कारी मंत्र को आपके सामने प्रस्तुत करने जा रहे हैं, जिसके सुनने और जपने से आपके जीवन के सभी संकटों का समाधान होगा और धन की कभी कमी नहीं होगी। यदि आपके ऊपर शनि की साढ़ेसाती है, कार्यों में बाधा आ रही है या जीवन में निराशा ने घर कर लिया है, तो यह मंत्र आपकी हर समस्या का समाधान है। शनि देव के इस मंत्र का उच्चारण करने से आपके जीवन में स्थिरता और समृद्धि आएगी, धन की भी कमी नहीं आएगी। भगवान शनि की कृपा से आपका जीवन सुख और शांति से भर जाएगा। हमने यह मंत्र विशेष रूप से शास्त्रों से निकालकर आपके लिए प्रस्तुत किया है ताकि आपके कष्टों का नाश हो और शनि देव की कृपा प्राप्त हो और शनि देव के सभी भक्तों को धन की अपार धन प्राप्त हो। प्रिय भक्तों, यदि आप भी चाहते हैं कि आपके जीवन में शनि देव का आशीर्वाद मिले तो कृपया हमारे इस चैनल को अभी सब्सक्राइब करें। साथ ही वीडियो को एक दिल से लाइक और कमेंट में जय श्री शनि देव अवश्य लिखें। साथ ही इस मंत्र को अधिक से अधिक लोगों तक शेयर करें। इस मंत्र को सुने और 108 बार इसका जप करें। इससे शनि देव आपके सभी दोषों का निवारण करेंगे और आपके जीवन धन से जुड़ी सभी समस्याओं को दूर करेंगे। यदि आप इसे 108 बार सुनते हैं तो आपके जीवन में सकारात्मक बदलाव आएंगे और समस्याएं समाप्त होंगी। भक्तों, अब इस अद्भुत और प्रभावशाली मंत्र को सुनते हैं जिसे हमने शास्त्रों से लिया है। भक्तों, इस मंत्र को पूरी श्रद्धा और विश्वास के साथ सुने। इसका चमत्कारी प्रभाव आपके जीवन के कष्टों को दूर करेगा और कभी धन की कमी नहीं होने देगा। ध्यान रखें, इसे नियमित रूप से सुने और इसका लाभ प्राप्त करें। हम आशा करते हैं कि यह मंत्र आपके जीवन में सुख, शांति और स्थिरता लाएगा। भक्तों, मंत्र कुछ इस प्रकार है। ओम नीलांजनम समाभासम रविपुत्रम यमाग्रजम छाया मार्तंड समूभूतम नमामि शनैश्चरम। ओम नीलांजनम समाभासम रविपुत्रम यमाग्रजम छाया मार्तंड समूभूतम नमामि शनैश्चरम। ओम नीलांजनम समाभासम रविपुत्रम यमाग्रजम छाया मार्तंड समूभूतम नमामि शनैश्चरम। ओम नीलांजनम समाभासम रविपुत्रम यमाग्रजम छाया मार्तंड समूभूतम नमामि शनैश्चरम। ओम नीलांजनम समाभासम रविपुत्रम यमाग्रजम छाया मार्तंड समूभूतम नमामि शनैश्चरम। ओम नीलांजनम समाभासम रविपुत्रम यमाग्रजम छाया मार्तंड समूभूतम नमामि शनैश्चरम। ओम नीलांजनम समाभासम रविपुत्रम यमाग्रजम छाया मार्तंड समूभूतम नमामि शनैश्चरम। ओम नीलांजनम समाभासम रविपुत्रम यमाग्रजम छाया मार्तंड समूभूतम नमामि शनैश्चरम। ओम नीलांजनम समाभासम रविपुत्रम यमाग्रजम छाया मार्तंड समूभूतम नमामि शनैश्चरम। ओम नीलांजनम समाभासम रविपुत्रम यमाग्रजम छाया मार्तंड समूभूतम नमामि शनैश्चरम। ओम नीलांजनम समाभासम रविपुत्रम यमाग्रजम छाया मार्तंड समूभूतम नमामि शनैश्चरम। ओम नीलांजनम समाभासम रविपुत्रम यमाग्रजम छाया मार्तंड समूभूतम नमामि शनैश्चरम। ओम नीलांजनम समाभासम रविपुत्रम यमाग्रजम छाया मार्तंड समूभूतम। नमामि शनैश्चरम्। ॐ नीलाञ्जनं समाभासं रविपुत्रं यमाग्रजं छायामार्तण्डसमुभूतं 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 नमामि शनैश्चरम्। ॐ नीलाञ्जनं समाभासं रविपुत्रं यमाग्रजं। छायामार्तण्डसमभूतं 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 नमामि शनैश्चरम्। ॐ नीलाञ्जनं समाभासं रविपुत्रं यमाग्रजं छायामार्तण्डसमुभूतं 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 नमामि शनैश्चरम्। ॐ नीलाञ्जनं समाभासं रविपुत्रं यमाग्रजं। छायामार्तण्डसमुद्भूतं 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 नमामि शनैश्चरम्। ॐ नीलाञ्जनं समाभासं रविपुत्रं यमाग्रजं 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 छायामार्तण्डसमुद्भूतं नमामि शनैश्चरम्। ॐ नीलाञ्जनं समाभासं। रविपुत्रं यमाग्रजं। छायामार्तण्डसमुभूतं नमामि शनैश्चरम्। ॐ नीलाञ्जनं समाभासं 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 रविपुत्रं यमाग्रजं। छायामार्तण्डसमुभूतं नमामि शनैश्चरम्।